अथ द्विपञ्चाशः सर्गः। तं दृष्ट्वा परमप्रीतो विश्वामित्रो महाबलः प्रणतो विनयाद्वीरो वसिष्ठं जपताम्बरम्। स्वागतं तव चेत्युक्तो वसिष्ठेन महात्मना आसनं चास्य भगवान् वसिष्ठो व्यादिदेशः। उपविष्टाय च तदा विश्वामित्राय धीमते यथा न्यायं मुनिवरः फलमूलमुपाहरत्। प्रतिगृह्यतु तां पूजां वसिष्ठादराजसत्तमः तपोऽग्निहोत्रशिष्येषु कुशलं पर्यपृच्छत्। विश्वामित्रो महातेज वनस्पतिगणे तदा सर्वत्र कुशलं प्राह वसिष्ठो राजसत्तमम्। सुखोपविष्टं राजानं विश्वामित्रं महातपः पपृच्छ जपतां श्रेष्ठो वसिष्ठो ब्रह्मणः सुतः। कच्चित्ते कुशलं राजन् कच्चिद्धर्मेण रञ्जयन् प्रजाः पालयसे राजन् राजवृत्तेन धार्मिक। कच्चित्ते संभृता भृत्याः कच्चित्तिष्ठन्ति शासने कच्चित्ते विजिताः सर्वे रिपवो रिपुसूदन। कच्चिद्बलेषु कोशेषु मित्रेषु च परन्तप कुशलं ते नरव्याघ्र पुत्रपौत्रे तथा नघ। सर्वत्र कुशलं राजा वसिष्ठं प्रत्युदाहरत् विश्वामित्रो महातेजा वसिष्ठं विनयान्वितम्। कृत्वा तौ सुचिरं कालं धर्मिष्ठौ ताः कथास्तदा मुदा परमया युक्तौ प्रियेतां तौ परस्परम्। ततो वसिष्ठो भगवान् कथान्ते रघुनन्दन विश्वामित्रमिदं वाक्य मुवाच प्रहसन्निव। आतिथ्यं कर्तुमिच्छामि बलस्यास्य महाबल तव चैवाप्रमेयस्य यथार्हं सम्प्रतीच्छमे। सत्क्रियां हि भवानेतां प्रतीच्छतु मया कृतां राजंस्त्वमतिथिः श्रेष्ठः पूजनीयः प्रयत्नतः। सत्क्रियां हि भवानेतां प्रतीच्छतु मया कृतां राजंस्त्वमतिथिः श्रेष्ठः पूजनीयः प्रयत्नतः। एवमुक्तो वसिष्ठेन विश्वामित्रो महामुनिः कृतमित्यब्रवीद् राजा पूजावाक्येन मे त्वया। फलमूलेन भगवन् विद्यते यत्तवाश्रमे पाद्येनाचमनीयेन भगवद्दर्शनेन च। सर्वथा च महाप्राज्ञ पूजार्हेण सुपूजितः नमस्तेऽस्तु गमिष्यामि मैत्रेणेक्षस्व चक्षुषा। एवं ब्रुवन्तं राजानं वसिष्ठः पुनरेव हि न्यमन्त्रयत धर्मात्मा पुनः पुनरुदारधीः। बाढमित्येव गाधेयो वसिष्ठं प्रत्युवाच यथा प्रियं भगवतस्तथास्तु मुनिपुङ्गव। एवमुक्तस्तथा तेन वसिष्ठो जपताम्बर आजुहाव ततः प्रीतः कल्माषीं धूतकल्मषम्। एह्यैष बले क्षिप्रं शृणु चापि वचो मम सबलस्यास्य राजर्षेः कर्तुं व्यवसितोऽस्म्यहं भोजनेन महार्हेण सत्कारं संविदत्स्व मे।
यस्य यस्य यथा कामं षड्रसेष्वभिपूजितं तत्सर्वं कामधुग्धिव्ये अभिवर्ष कृते मम रसेन्नान्नेन पानेन लेह्यचोष्येण संयुतं अन्नानां निचयं सर्वं सृजस्व शबले त्वर। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे द्विपञ्चाशत् सर्गः।